व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः पूर्वदिने संहितायाम् आङ्माङ्गोश्च इति सूत्रद्वयस्य व्याख्यानं जातम् आसीत्। तत्र संहितायाम् इति सूत्रे कैयटस्य यः मुख्यः विचारः वर्तते तस्य विषये किञ्चित् चिन्तनम् अवशिष्टम् आसीत्। अतः पूर्वं तद्विषये किञ्चित् विचारः भवति, अनन्तरं दीर्घात् पदान्ताद्वा इको यणचि इति सूत्रविषये विचारः भविष्यति। अत्र भाष्यकारः अत्र अधिकरणं नाम त्रिः प्रकारं व्यापकम् औपश्लेषिकं वैषयिकम् इत्युक्तवान्। अग्रे तावत् भाष्यकारः कथयति यत् शब्दस्य शब्देन कः अन्यः अभिसंबन्धः भवितुम् अर्हति अन्यततः उपश्लेषात्। तो अत्र अन्यततः उपश्लेषात् इति प्रतीकमादाय कैयटः विचारयति ननु च आर्धातुके इत्यादौ विषय सप्तमी पक्षस्य आश्रितत्वात् कथम इह संबंधांतरा भावः। अत्र प्रश्नः भवति आर्धातुके इति अधिकार सूत्रं वर्तते। तो अत्र आर्धातुक विषय एवं विषयिक सप्तमी अत्र स्वीकृता वर्तते। तेन विषय वैषयिक सप्तम्याः आश्रयणात् अत्र औपश्लेषिकस्य स्वरूपस्य स्थितिः कथं भवितुमर्हति इति धिया अयं प्रश्नः अत्र उत्थापितः वर्तते। कथं इह सम्बन्धान्तराभावः उच्यते। यदा सामान्यस्य प्राधान्यम् आश्रियते तदा तेन पौर्वापर्याभावात् विषयभाव आश्रियते। अर्थात यदा सामान्यस्य संबंधस्य यदा प्राधान्यम् आश्रियते तदा तेन पौर्वापर्याभावात् अर्थात तेनैव सामान्य संबंधेन पौर्वापर्यभावः भवति इति कृत्वा तत्र विषयभावः आश्रियते अर्थात विषयता तत्र संबंधः भवति। विशेषस्य तु प्राधान्ये आश्रियमाणे यदा विशेषस्य संबंधस्य प्राधान्यत्वेन अंगीक्रियते तदा तेन पौर्वापर्य संभवात् तत्र उपश्लेषस्य आश्रयणं क्रियते। तत्र इको यणचि इत्यादौ तादृशः विशेषः अत्र वर्तते। तत्र सः विशेषात्र प्राधान्येन आश्रियते न तु सामान्यम् इति न कश्चित् दोषः। तात्पर्यं यत्र कश्चन संबंध विशेषः न निर्धारितः भवति तत्र विषये अत्र विषयतः संबंधः आश्रियते। वैषयिका सप्तमी तत्र वैषयिकी सप्तमी तत्र भवति। किन्तु यत्र विशेषस्य प्राधान्यं वर्तते तत्र विशेषस्य प्राधान्ये आश्रियमाणे तत्र पौर्वापर्य संभवः भवति इति कृत्वा उपश्लेषस्य आश्रयणं क्रियते। धात्रिकोणे इत्यादौ विशेषः
तत्र प्राधान्येन आश्रियते न तु सामान्यम् इति अत्र को दोषः न भवति। यदा उपश्लेषस्य आश्रयणं क्रियते तदा उपश्लेषे चाश्रिते निर्दिष्टग्रहणमपि करणीयं न भवति। कथम्? अव्यवहितयोः उपश्लेषाभावात्, अर्थात तत्र अव्यवहितयोः एव उपश्लेषाभावात् उपश्लेषनिमित्त कार्य प्रसंगात्। तात्पर्यं किं भवति? यदा व्यवहित अव्यवहितयोः उपश्लेषः भवति, व्यवहितः श्लोके उपश्लेषः न भवति। अतः अत्र तस्मिन् दृष्टे पूर्वस्य सूत्रस्य आवश्यकता एव नास्ति। कथं? संहिताधिकारस्य आश्रयणात् अत्र यदा संहितायाम् इत्यत्र औपश्लेषिकाधिकरणिका सप्तमी भवति तदा औपश्लेषोनाम् अव्यवहितयोः स्थितिर्भवति। यतोहि व्यवहितयोः उपश्लेषस्य स्थितिर्न भवति, अव्यवहितयोः उपश्लेषस्य स्थितिः भवति। अव्यवहितयोः उपश्लेषस्य संभवात् अव्यवहितयोः उपश्लेषस्य असंभवात् उपश्लेष निमित्त कार्यस्य स्थिति स्वयमेव भवति। यत्र तु व्यवधानं वर्तते तत्र व्यवहितयोः उपश्लेषाभावात् तत्र उपश्लेष निमित्त कार्यस्य अप्रसंगः एव स्यात्। अतः संहिताधिकारे एव तत्र कार्यं भवतु, अथवा संहिताधिकारस्यापि आवश्यकता नास्ति। संहितायाम् अधिकारे च प्रत्याख्यात संहिता संज्ञापि प्रयोजनभात् प्रख्यातयोः। तो संहिता ग्रहणस्यापि आवश्यकता न वर्तते, संहिता इत्यधिकारस्यापि आवश्यकता न वर्तते। अथ च तस्मिन् दृष्टे पूर्वस्य इत्यस्यापि आवश्यकता न वर्तते। अत्र इको यणि इत्यत्र अच यत्र या सप्तमी तदा औपश्लेषिकी सप्तमी यदा आश्रियते तेन अव्यवहितयोः एव उभयोः सत्त्वात् उद्देश्यनिमित्तयोः अत्र कार्यस्य सत्त्वात् अत्र एतेषां सूत्राणाम् आवश्यकता एव नास्ति इति प्रतिपादितवान् अत्र कैयटः। एतद्विषये अत्र नागेशः तत्र विषये कथयति। तत्र नागेशस्य कथनं यद् वर्तते तद्विषये अत्र ध्यानं देयम्। यतोहि नागेशः अत्र कटे आस्ते कटे तिष्ठति इति भाष्यप्रयोगः वर्तते। तत्र कटे तिष्ठति इति भाष्यप्रयोगः क्षमताम् अत्र कैयट प्रयोगः वर्तते। यतोहि व्यापकम् इत्यस्य औपश्लेषिकम् इत्यस्य कैयटः उदाहरणं तत्र वदति। यथा कटे तिष्ठति, मथुरायां वसति, सर्वावयवव्याप्यस्य अभावात् कटादेः व्यापकत्वाभावः इति रूपेण तत्र समाहितम्। कटे तिष्ठति इत्यत्र उदाहरणविषये नागेशः लिखति औपश्लेषिक शब्देन संयोग समवाय मूलकः गौणः आधारः सर्वोपि उच्यते इति तद्भावः। औपश्लेषिक शब्देन कस्य संबन्धस्य ग्रहणं भवति तदा उच्यते संयोग समवाय मूलकः गौणः आधारः सर्वोपि उच्यते इति कथनस्य आशयः। संयोग मूलकः समवाय मूलकः, यथा कटे आस्ते इत्यत्र संयोग मूलकः संबंधः वर्तते, घटे नीलम इत्यत्र समवाय संबंधेन वर्तते। तो एवं रीत्या अत्र संयोग समवाय मूलकः यः गौणः आधारः सः सर्वोपि आधारः अनेन उच्यते। व्यापक आधार एव मुख्यः आधारः इति स्वरितेनाधिकारः साधकत्वं करणम् इति सूत्रभाष्ये स्पष्टं वर्तते। अतएव मासे अतिक्रान्ते यद्दीयते तस्य मासः औपश्लेषिकम् अधिकरणम् इति तत्र दीयते सूत्रे भाष्यकारेण स्पष्टतया उद्घोषितम्। गंगायां घोषः इत्यपि अत्र औपश्लेषिकम् अधिकरणम्। औपश्लेषिक शब्दस्य अर्थः कः भवति? उपसमीपे श्लेषः सम्बन्धः, उपश्लेषः, उपश्लेषकृतम् औपश्लेषिकम्, उपश्लेषेन कृतम् इति औपश्लेषं तेन कृतम् इति सूत्रेण अत्र ठक् प्रत्ययः।
किंच श्लेषस्य मुख्यस्य सर्वाधार व्यापि रूपस्य समीपम यत् आधारीय यत् किंचित अवयव व्यापि रूपम तत्कृतम औपश्लेषिकम भवति समीपम यथा कटे आस्ति इति रूपेण अत्र विचारः सञ्जातः। गौड़ मुख्य साधारणेन त्रेधा विभागः भाष्ये अत्र कृतः वर्तते। सर्वं चेदं समीपवाच्यमेव गंगायां घोष इत्यादौ न प्रकृतेः नापि प्रत्ययस्य लक्षण इति बोध्यं। खे शकुनयः इत्यादौ आकाशकल्पित देश संबंधात् तत्र अपि वैषयिकम् आधारमत्र भवति। गुरौ वसति तृष्यस्य गुरुवधीनायां वृत्तौ वैषयिकम् अधिकरणमत्रापि भवति। एवं संयोग समवाय संबंधेन च आधारः तद्रिक्तं सर्वं वैषयिकं वर्तते। तो संयोग संबंधेन च आधारः तद्रिक्तं सर्वं वैषयिकं भवति इति रूपेण अत्र कैयटः क्षमतां नागेशोऽपि अत्र प्रतिपादितवान्। अधुना वयं तत्र मुख्य सूत्र विषये विचारं कुर्मः। तत्र दीर्घात् इति सूत्रं पदान्ताद् वा इति सूत्रम् इति सूत्रद्वयं भाष्ये सहैव व्याख्यातम् एकत्रैव व्याख्यातं वर्तते। तत्र दीर्घात् इति सूत्रविषये पूर्वं कीदृशं विचारं विदधाति काशिकाकारः तावद् वयं विचारयामः। अत्र शितुक् इति सूत्रात् अत्र क्षमतां छेतुक् इति सूत्रात् अत्र सर्वमपि अनुवर्तते। अर्थात् छे इत्यपि अनुवर्तते तुक् इत्यापि अनुवर्तते। तेन एतत् सूत्रस्य अर्थः भवति दीर्घात् परः यः छकारः तस्मिन् पूर्वस्य तस्यैव दीर्घस्य तुगागमः भवति। अर्थात दीर्घात् परः यः छकारः तस्मिन् अर्थात तस्मिन् परे यत् पूर्वम् अर्थात तत्र दीर्घात् परस्य छकाराव्यवहित पूर्वस्य दीर्घस्य तुगागमः भवति इत्यर्थः। तेन ह्रीच्छन्दति म्लेच्छति अपचाच्छायते विचाच्छायते इत्यत्र सर्वत्र अत्र ह्रीच्छति इत्यत्र ह्री इत्यत्र दीर्घः ईकारः वर्तते ततः तुगागमः भवति छकारे परे। एवं म्लेच्छयति अत्र म्लेच्छ इति वर्तते अत्र तुगागमः भवति। एवं अपचाच्छायते इत्यत्र अत्र चा घटकस्य आकारस्य दीर्घत्वात् ततः छकारे परे पाक पकार घटकस्य आकारस्य अत्र तुगागमः भवति। एवं विचाच्छायते इत्यत्रापि तथैव बोध्यते। इत्थं सर्वत्र अत्र दीर्घात् इति सूत्रेण तुगागमे सति एते प्रयोगाः सिद्ध्यन्ति। एवमेव अत्र तावत् पदान्ताद् वा इति सूत्रं वर्तते। अत्र दीर्घात् इति सम्पूर्णं सूत्रम् अथ च छे च इति सूत्रम् इति सूत्रद्वयं सर्वतः अनुवर्तते। तेन एतस्य अर्थः भवति पदान्तात् दीर्घात् परः यः छकारः तस्मिन् परे पूर्वस्य तस्यैव दीर्घस्य पूर्वेण नित्यं प्राप्तः यः तुगागमः सः अत्र विकल्पेन भवति। यथा कुटीच्छाया इत्यत्र कुटीधन छाया कुट्याः छाया कुटीच्छाया कुटीच्छाया अत्र रूपद्वयं भवति। यदा तुगागमः तदा अत्र अनुबन्धलोपे तकारस्य अत्र निश्चित्वे सति कुटीच्छाया इति भवति। यदा तुगागमः न भवति तदा कुटीच्छाया। एवमेव कुवलीच्छाया कुवलीच्छाया इति रूपद्वयं जायते। विश्वजनादीनां छन्दसि वा तुगागमः भवति इति वक्तव्यम्। अर्थात विश्वजनप्रभृतयः ये शब्दाः सन्ति तस्मात् छकारे परे तस्य
विश्वजनादि गणपठितस्य शब्दस्य तुगागमः भवति। यथा विश्वजनच्छत्रं विश्वजनच्छत्रं कारद्वयं विजायते। न च छायां न च छायां कारवोपरं न छायां करवोपरम् अर्थात् अत्र एतस्य यत् तात्पर्यं वर्तते अत्र न च छाया करवोपरम् अत्र न इति पदं छायाम् इति पृथक् पदं वर्तते। अत्र नकारः पदान्तः भवति। तस्मात् छाया इति पद घटक छकारे परे अत्र नकारस्य तुगागमः भवति पदान्ताद् वा इत्यनेन तेन तुगागमे अनुबन्धलोपे तकारस्य त्वे सति नच्छायां करवोपरम् इति भवति। तत्र तुगागमाभावे न छायां करवोपरम् इति एवं रूपद्वयस्य सिद्धिः अत्रापि जायते प्रयोगत्वेन। तीर्थम् अनयोः सूत्रयोः विचारः अत्र काशिकाग्रन्थे समागतः। अधुना तावत् वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः किं कथयति? भाष्यकारः अत्र किमपि अधिकं न ब्रूते, केवलम् एकमेव वार्तिकम् अत्र प्रस्तौति। तद्वार्तिकमस्ति दीर्घात् पदान्ताद्वा विश्वजनादीनां छन्दसि, अर्थात् दीर्घात् परस्य अत्र दीर्घाच्छकारे परे एवं पदान्तात् दीर्घाच्छकारे परे अत्र यः दीर्घः पदान्तो वा दीर्घः तस्य पदान्तो वा दीर्घ पदान्तो वा दीर्घः सामान्य दीर्घो वा जैसे तुगागमः भवति तत्रापि विश्वजनादीनां विषये भवति विश्वजनादीनां छन्दसि। अर्थात् दीर्घात् पदान्ताद् वा इत्यत्र विश्वजनीनां छन्दसि व्याख्यानं विश्वजनस्य छत्रं विश्वजनक्षत्रं न छायां कुर्वोपराम अत्र न सछायां कुर्वोपराम। एवं रूपेण अत्रापि तत्र तुगागम कार्यं भवति। तेन अत्र एतेषां प्रयोगाणां सिद्धिः भवति। ते च प्रयोगाः वर्तन्ते यथा न छायां कुर्वोपरां न छायां कुर्वोपरां विश्वजनस्य छत्रं विश्वजनीयस्य क्षत्रम् एवं रूपेण एतस्य व्याख्यानम्। अर्थात् अधिकः विचारः अत्र नास्ति इति ध्येयम्। अग्रे तावत् इको यणचिति प्रसिद्धं सूत्रं वर्तते तत्र विचारोऽपि भूयान् वर्तते। पूर्वं काशिकाकारः एतद्विषये किं वक्ति तावत् विचारयामः। अनन्तरम् अत्र एतत्सूत्रस्य विषये भाष्यदृष्ट्या विचारः भवति। इको यणचिति सूत्रविषये कथयति काशिकाकारः अचिपरतः इकः यणादेशः भवति। अचिपरतः इकः यणादेशः भवति। इकः अर्थात् इकः स्थाने यणादेशः भवति। यथा दध्यत्र मध्वत्र कर्त्रार्थं हर्त्रार्थं लाकृति अत्र चत्वारः प्रयोगाः दत्ताः सन्ति। दधि अत्र इति इकार विषयकः, मधु अत्र इति उकार विषयकः। एवमेव तत्र उदाहरणमत्र दत्तं वर्तते। मधु अत्र इति उदाहरणं वर्तते। एवं ऋकारस्य कर्तृ अर्थम् इति हर्तृ अर्थम् इति लृकार विषये लृ आकृतिः लाकृतिः इति एवं रूपेण एते प्रयोगाः अत्र दत्ताः सन्ति। अतएव एतस्य सूत्रस्य अर्थः अत्र कृतः वर्तते। अचिपरतः इकः यणादेशः भवति। अचिपरे इकः स्थाने यणादेशः भवति। तो एवं रीत्या एतस्य सूत्रस्य विषये व्याख्यानं कुर्वन् काशिकाकारः अग्रे तत्र एकं वार्तिकं प्रस्तौति। तद्वार्तिकमस्ति इकाः प्लुत पूर्वस्य सवर्ण दीर्घबाधनार्थं यणादेशो वक्तव्यः। ओम ई इंद्रम भो ई इंद्रम। तो एवं रूपेण अत्र उच्यते
प्लुत पूर्वस्य इकः सवर्ण दीर्घवारार्थम यणादेशः वक्तव्यः। प्लुत पूर्वस्य इकः एवं भूतः इक यस्मात् प्लुतः पूर्वः स्यात् तथा भूतस्य इकः सवर्ण दीर्घवाहनार्थम यणादेशः वक्तव्यः। यथा भो इ इंद्रम, भो इ इंद्र, भो इंद्रम इति वर्तते। अत्र उदाहरणं तो एवं रीत्या एतस्य विषयस्य विचारः अत्र सञ्जातः वर्तते। अग्रे तावत् काशिकाकारः कथयति अचीति चायम् अधिकारः सम्प्रसारणाच्च इति यावत्। युकोणचि घटकः यः अच् इति पदं वर्तते तस्य अच् इत्यस्य अधिकारः सम्प्रसारणाच्च इति सूत्रं यावत् वर्तते, अर्थात् सम्प्रसारणाच्च इति सूत्रम् अधिव्याप्य एतस्य सूत्रस्य अधिकारः अत्र प्रकीर्तितः अस्ति। युकोणि सूत्रविषये तावत् भाष्यकारः कथयति प्रथममेव अत्र पदकृत्य विषयक चर्चा चलति। अर्थात् अत्र ग्रहणस्य प्रयोजनं किमस्ति, किमर्थम् अत्र ग्रहणं क्रियते, ग्रहणं किमर्थम्? यदा उच्यते इकः स्थाने यण् भवति, यदा एवम् उच्यते तर्हि अग्निचिदत्र सोमसुदत्र अत्र न क्रियते ग्रहणं, तर्हि अच्मात्रे स्यात्। अग्निचिदत्र मधुचिद सोमसुदत्र अत्रापि स्यात्। नैषदस्ति इति प्रयोजनम्। अर्थात् एतत् उदाहरणम् एतस्य न भवितुमर्हति। कथं जस्त्वम् अत्र बाधकं भविष्यति। अत्र तु जस्त्वं स्यात् अग्निचित् इत्यत्र ची घटकस्य तकारस्य जस्त्वं स्यात् सोमोदोत्तरता तथैव बोध्यम्। उच्यते वक्ष्यमाणस्य अभिप्रायस्य तो एवं रीत्या अत्र जस्त्वम् अत्र बाधकं भविष्यति, अर्थात् परत्वात् तत्र जस्त्वं बलवत् स्यात्। तेन उभयोः अपि अनित्यत्वात् अत्र एतस्य प्रतिषेधः वक्तव्यः। कथं तत्र शब्दान्तरमनुप्राप्नुवन् विधिरनित्या भवति इति युकोयणि सूत्रस्यापि अनित्यत्वं स्यात्। तस्य अनित्यत्वे अत्र पूर्ववत् तत्र कार्ये सति तथैव रूपस्य ग्रहणं तत्र भविष्यति। एवं रूपेण अत्र परिकल्पितम्। अग्रे तावत् तत्रैव उच्यते जस्त्वं न सिद्धं यणमत्र पश्य। अर्थात् जस्तु विषये अत्र चिन्तनं त्यजतु। असिद्धम् अत्र जस्तु, तस्य असिद्धत्वात् तत्र यणादेशः प्राप्नोति इति कथनं वर्तते। तदा उच्यते यश्च अपदान्तः हलश्च पूर्वः। यश्च अपदान्तः हल वर्तते, अचश्च पूर्वः वर्तते, तस्य एक अग्रे तावत् उच्यते यश्चापदान्तः हलचश्च पूर्वः। यश्च अपदान्तः हल, यश्च अपदान्तः अच्, ततः पूर्वः तस्य प्राप्नोति। यथा पचति इत्यत्र सर्वत्र न प्राप्नोति। एवं रीत्या यश्च अपदान्तः हल अचश्च पूर्वः, अपदान्तः हल भवतु अचः तस्मात् पूर्वः स्यात्, तस्य अत्र प्राप्नोति। तत्र प्रश्नः भवति किं तर्हि स्यात्। एवं तर्हि अर्थात् पदान्तस्य जस्त्व विधानात् अपरान्तः हलः तो एवं रीत्या अग्रे तावत् एतस्य विषये तत्र भाष्यकारः लिखति दीर्घस्य यण, दीर्घस्य यणादेशः वक्ष्यामि। यद् दीर्घग्रहणं कर्तव्यम् उच्यते न कर्तव्यम्, प्रकृतम् अनुवर्तते। प्रश्नः भवति क्व प्रकृतं, कस्मात् तत्र दीर्घात् इत्यस्य अनुवृत्तिर्भवति। उच्यते दीर्घात् पदान्ताद् वा इत्यस्मात् दीर्घात् इत्यस्य अनुवृत्तिः स्यात्। तस्मात् तद्वै पंचमी निर्दिष्टं षष्ठी निर्दिष्टेन च इह अर्थः।
उच्यते तत्र पंचमी निर्दिष्टं वर्तते। अत्र आवश्यकता का वर्तते? षष्ठी निर्दिष्टस्य आवश्यकता वर्तते, किन्तु षष्ठी निर्दिष्टस्यैव स्थाने कार्यं भवति इति ज्ञायते। अचित्तेषा या सप्तमी दीर्घात् इति पंचम्या षष्ठीं प्रकल्पयिष्यति, अत्र न दोषः भविष्यति। अनया रीत्या अचित्यत्र तो अग्रे तावत् उच्यते दीर्घस्य यणादेशं वक्ष्यामि। तद्दीर्घं कर्तव्यं न कर्तव्यं प्रकृतम् अनुवर्तते। कस्मात् प्रकृतात्? दीर्घात् पदान्ताद् इति दीर्घात् अत्र। तदा उच्यते तत्र तु पंचमी निर्दिष्टम्, अत्र तु षष्ठी निर्दिष्टेन आवश्यकता वर्तते। तदा उच्यते अचित्येषा सप्तमी दीर्घात् इति पंचम्या षष्ठीं प्रकल्पयिष्यति। यथा पूर्वदिने उक्तमासीत्, अर्थात् यत्र पंचमी वर्तते तस्य भिन्नं यत् पदं प्रथमान्तं द्वितीयान्तं वा तस्य तावत् अत्र ग्रहणं भवितुमर्हति। अतएव अत्र षष्ठी निर्दिष्टेन च हि अर्थान च पंचमी निर्देशे। तो एवं रीत्या एतद् विषये अत्र विचारः सञ्जातः। अग्रे तावत् उच्यते अचितेषा सप्तमी दीर्घात् इति पंचम्या षष्ठीं प्रकल्पयिष्यति तस्मिन् निर्दिष्टे पूर्वस्य इति रूपेण। अग्रे तावत् उच्यते ह्रस्व इति प्रवृत्तम्। ह्रस्व ग्रहणे प्रकृतम् अनुवर्तते। प्रश्नः भवति कस्मात् सूत्रात् ह्रस्वम् इत्यस्य अनुवृत्तिर् जायते? उच्यते ह्रस्वस्य पिति कृति तुक् इति सूत्रेण भवति। तो अत्र ह्रस्वस्य पिति कृति तुक् इति विषये अत्र चिन्तनं भवति। यदि तदनुवर्तने कार्यात् परस्य एवं रीत्या तत्र विचारः सञ्जातः। अग्रे तावत् सम्बन्धम् अनुवर्तिष्यते। उच्यते सम्बन्धस्य अनुवर्तनं भविष्यति। कुत्र ह्रस्वस्य प्रकृतितुक् इति? संहितायां ह्रस्वस्य प्रकृतितुक्। संहिता विषये ह्रस्वस्य तत्र कृत् प्रत्ययः भवति। पित् परे एवं रूपेण कश्चन तत्र नियमः भवेत्। एवं तत्र कृतमस्ति। अग्रे तावत् उच्यते संहितायां ह्रस्वस्य पित्कृतुक् छे च ह्रस्वस्य पित्कृतुक् आंग मोंगस्य ह्रस्वस्य पित्कृतुक् दीर्घात् पदान्ताद् ह्रस्वस्य पित्कृतुक् तथा हि को ह्रस्वस्य इति वर्तते पिति कृति तुक् इति निवृत्तम्। अत्र एवं रीत्या एतस्य विषये चिन्तनमस्ति। अर्थात् अत्रापि गोयनका इति विषये तत्र एवं अग्रे तावत् उच्यते यत् विकोणचि ह्रस्वस्य इति वर्तते प्रीतिकृत्तुक् इति निवृत्तम् इह तर्हि प्राप्नोति चयनं चायकः लावकः लावकः। तत्र आयादयः अत्र बाधकाः भविष्यन्ति। इह तर्हि प्राप्नोति खट्वेन्द्रः मालेन्द्रः खट्वैलकः मालैकः। एतद्विषयेऽपि उच्यते गुणवृद्धिवाध्यम्। अर्थात् तत्र गुणेन वृद्ध्या च अत्र बाधिके भविष्यतः। अतः न बहुत्र स्यात्। एवं तर्हि अत्र प्रयोजनं वर्तते युगोणितेन यणा यथा स्यात् यद् अन्यत् प्राप्तर्माभूत् एतदर्थम् अत्र तस्य ग्रहणं करणीयम्। तो एवं एतस्य व्याख्यानं वर्तते। एवमेव अत्र अयादयः अत्र बाधकः भविष्यति। एवं तर्हि खट्वेन्द्रः मालेन्द्रः खट्वैलकः मालैककः अत्रापि तत्र प्राप्नोति। तदा उच्यते गुणवृद्धिवाद्यम्। अत्र गुणवृद्धिः अत्र बाधके भविष्यतः। एवं तर्हि प्रयोजने युको यणचि यणेव यथा स्यात् यत् अन्यत् प्राप्तं माभूत् किं च अन्यत् प्राप्नोति शाकलम् अर्थात् ह्रस्वः प्राप्नोति। तो सित नित्य समासयोः शाकल प्रतिषेधः चोदहरिष्यति स न वक्तव्यः। तस्य कथनस्य तत्र स्थितिर्नास्ति। कथं वक्तव्यः? यणादेशः प्लुतपूर्वस्य। यणादेशः यः भवति स प्लुतपर्वस्य चेति वक्तव्यः। जैसे अग्ना इ इन्द्रः अत्र अग्ना इत्यत्र प्लुत वर्तते।
इ इंद्रः तत् पूर्वस्य इंद्र शब्दस्य अत्र सरस्वती पूजनात् अत्र विषये कथितमस्ति यत् यणादेशः यत्र भवति प्लुत पूर्वस्य यदा अग्ना इ इंद्रमत्र अग्ना इत्यत्र प्लुत वर्तते इ इंद्रविद पृथक् वर्तते अत्र कार्यं भवितुमर्हति तेन आ इ आष्टा इंद्रम एवमेव ऐसा तो एवं अग्रे तावत् उच्यते अग्ना इ आशा अग्ना इ आशपाशा एवं रूपेण अत्रापि यणादेश प्लुत पूर्वस्य इत्यस्यापि उदाहरणमत्र दत्तं वर्तते एवमेव पटा उ आशा पटा इ आशा एवमेव अत्र विषयेपि तत्र चिन्तनमस्ति यणः प्लुत पूर्वस्य विषये पटावु उदकं पटाबुदकं अग्ना इ आशा अग्नि अग्ना यासा पटा उ आशा पटा उ याशा एवं रूपेण तत्र वर्तते किम कारणं न सिद्ध्यति असिद्धः प्लुतः प्लुत विकार विभौ तो प्लुत विकार के विषय में एवं एतस्य चिन्तनं वर्तते अग्रेपि भूयान् विचारः किन्तु कार्यान्तरस्य महत्वपूर्णसत्त्वात् तत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।